नान्तः पुल्लिङ्गः राजन् शब्दः। नान्तः पुल्लिङ्गः राजन् शब्दः। नान्तः पुल्लिङ्गः राजन् शब्दः। नान्तः पुल्लिङ्गः राजन् शब्दः। राजा राजानो राजानः। राजा राजानौ राजानः। राजा राजानौ राजानः। राजा राजानौ राजानः। स्वामी என்ன சொன்னாருன்னு। राजन राजा हे राजन हे राजानो हे राजानः। हे राजन हे राजानौ हे राजानः। हे राजन हे राजानौ हे राजानः। हे राजन हे राजानौ हे राजानः। राजानं राजानो राज्ञः। राजानं राजानौ राज्ञः। राजानं राजानौ राज्ञः। राजानं राजानौ राज्ञः। राज्ञा राजभ्याम राजभिः। होटल राज्ञा राजभ्यां राजभिः। राज्ञा राजभ्यां राजभिः। राज्ञा राजभ्यां राजभिः। राजा राजानो राजानः। हे राजन् हे राजानो हे राजानः। राजानं राजानो राज्ञः। राज्ञा राजभ्यां राजभिः। नान्तः पुल्लिङ्गः राजन् शब्दः। राजा राजानौ राजानः। हे राजन् हे राजानौ हे राजानः। राजानं राजानौ राज्ञः। राज्ञा राजभ्यां राजभिः। राज्ञे राजभ्यां राजभ्यः। राजभ्यां राजभ्यः। राज्ञे राजभ्यां राजभ्यः। राज्ञे राजभ्यां राजभ्यः। राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राज्ञोः राज्ञाम्। राज्ञः राज्ञोः राज्ञः राज्ञः सेटा बोल देंगे। राज्ञः राज्ञः राज्ञोः राज्ञः। राज्ञि राज्ञि राजनि राज्ञोः राजसु। शत्रु राज्ञी राजनी राज्ञोः राजसु। राज्ञी राजनी राज्ञोः राज्ञे राजभ्यां राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राज्ञोः राज्ञां। राज्ञि राजनि राज्ञोः राजसु। अन्तः पुल्लिङ्गः राजन् शब्दः। राजा राजानौ राजानः। राजन् राजा हे राजन् हे राजानौ हे राजानः। राजानं राजानौ राज्ञः। राज्ञा राजभ्यां राजभिः। राज्ञे राजभ्यां राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञः राज्ञोः राज्ञां। राज्ञी राज्ञी राजनी राज्ञोः राजसु। राजा राजानौ राजानः। हे राजन् हे राजानौ हे राजानः।
राजानम राजानम राज्ञः राज्ञा राज्यम राजभिः राज्ञे राघभ्यं राजभ्यं राजभ्यः राज्ञः राजभ्यं राजभ्यः राज्ञः राज्ञोः राज्ञां राज्ञीन् राजनी राज्ञोः राजसु नान्तः पुल्लिङ्गः राजन् शब्दः राजा राजानो राजानः हे राजन् हे राजानो हे राजानः राजानं राजानो राज्ञः राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञो राज्ञां राज्ञि राजनि राज्ञो राजसु नान्तः पुल्लिङ्गः राजन् शब्दः राजा राजानौ राजानः हे राजन् हे राजानौ हे राजानः राजानं राजानौ राज्ञः राज्ञा राजभ्यं राजभिः राज्ञे राजभ्यं राजभ्यः राज्ञः राजभ्यं राजभ्यः राज्ञः राज्ञोः राज्ञां राज्ञी राजनी राज्ञो राज्ञी राजनी राज्ञोः राजसु नान्तः पुल्लिङ्गः राजन् शब्दः राजा राजानौ राजानः हे राजन् हे राजानौ हे राजानः राजानं राजानौ राज्ञः राज्ञा राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञोः राज्ञा राज राज्ञां राज्ञी राजनी राज्ञो राज्ञोः राज राज्ञी राजनी राज्ञोः राजसु नान्तः पुल्लिङ्गः राजन् शब्दः राजा राजानौ राजानः हे राजन् हे राजानौ हे राजानः राजानं राजानौ राज्ञः राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञोः राज्ञां राज्ञी राजनी राज्ञोः राजसु इकारान्तः पुल्लिङ्गः पतिशब्दः इकारान्तः पुल्लिङ्गः पतिशब्दः इकारान्तः पुल्लिङ्गः पतिशब्दः इकारान्तः पुल्लिङ्गः पतिशब्दः पतिः पती पतयः पतिः पति पतयः पतिः पति पतयः पतिः पति पतयः हे पते हे पति हे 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 पतयः
पतिम पति पतीन। पतिम पति पतिन, पति पतिम पति पतिन, पतिम पति पतिन, पत्या पतिभ्याम पतिभिः। पत्या पतिभ्याम पतिभिः, पत्या पतिभ्याम पतिभिः, पत्या पतिभ्याम पतिभिः, पत्ये पतिभ्यां पतिभ्यः। पत्ये पतिभ्यां पतिभ्यः। ये पतिभ्याम गतिभ्यः, पत्ये पतिभ्याम पतिभ्यः, पत्ये पतिभ्याम पतिभ्यः, पत्ये पतिभ्याम पतिभ्यः, पत्युः पतिभ्यां पतिभ्यः। पत्युः पतिभ्याम पतिभ्यः, पत्युः पतिभ्याम पतिभ्यः, नहीं पता, पत्युः पति पत्युः नहीं, पत्युः, त्युः नहीं, त्युः ह्रस्व छे। पत्युः पतिभ्यां नहीं थे, पतिभ्यां ती ह्रस्व। पत्युः पत्युः पतिभ्याम नहीं, पतिभ्यः, तो स्पष्ट संभळावा जोई। यू मां जे ऊ छे ने एने नी बहु लंबावानो। पत्युहु तो ने यो तो संभळावा जे, पत्युः पत्युहु नहीं। पत्युः पतिभ्याम पतिभ्यः, हाँ, एवी पत्युः पतिभ्याम पतिभ्यः, पत्युः पतिभ्याम पतिभ्यः, पत्युः पत्युहु पतिभ्याम पतिभ्यः, पत्योः पतीनाम। पत्योः पतीनां, पत्युः पत्योः पतीनां, नहीं भगत, पत्युः पत्योः फू लंबा वो छो। पत्युहु पत्युहु नहीं, पत्युहु पत्युः पत्योः पतीनां, पत्युः पत्योः पतीनां, पत्युः पत्योः पत्युः पत्योः पतीनां, पत्यौ पत्योः पतिषु। पत्यौ पत्योः पतिषु, पत्यौ पत्योः पतिषु, पत्यौ पत्योः पतिषु, इकारान्तः पुल्लिङ्गः पतिशब्दः। पतिः पति पतयः। हे पते हे पति हे पतयः। पतिं पति पतीन्। पत्या पतिभ्यां पतिभिः। पत्ये पतिभ्यां पतिभ्यः। पत्युः पतिभ्यां पतिभ्यः। पत्युः पत्योः पतीनां। पत्यौ पत्योः पतिषु। पत्यौ पत्यौ हेलो। हाँ गुरु जी, हाँ हाँ, आखो शब्द बोली गयो। इकारान्तः पुल्लिङ्गः पतिशब्दः, पतिः पति पतयः, हे पते हे पति हे पतयः, पतिं पति पतीन्, पत्या पतिभ्यां पतिभिः, पत्ये पतिभ्यां पतिभ्यः, पत्युः पतिभ्यां पतिभ्यः, पत्युः पतिभ्यः नहीं, नहीं नहीं पत्युः भगत, पतिभ्यः नहीं थे, पतिभ्यः। भ्यः संयुक्ताक्षर छे, संयुक्ताक्षर ने हमेशा थोड़ा प्रेस करीने बोलवाना। पतिभ्यः पत्युः पतिभ्यां पतिभ्यः, नहीं, पत्युः वही बोल पत्युः पड़े हैं। पत्युः नहीं, पत्युः, युहु। पत्युः हाँ, पत्युः पतिभ्यां पतिभ्यः, पत्युः पत्योः पतीनां, पत्यौ पत्योः पतिषु, पतिः पति पतयः, हे पते हे पति हे पतयः, पतिं पति पतीन्, पत्या पतिभ्यां पतिभिः, पत्ये पतिभ्यां पतिभ्यः, पतिभ्यः क्या
पत्युः पतिभ्यां पतिभ्यः पत्युः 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 पत्योः पतीनां पत्यौ पत्योः पतिषु पतिः पति पतयः हे पते हे पति हे पतयः पतिं पति पतीन् पत्या पतिभ्यां पतिभिः पत्येत् पतिभ्यां पतिभ्यः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पतीनां पत्यौ पत्योः पतिषु हाँ 50 नंबर शब्द इकारांतः पुल्लिंगः सखी शब्दः। इकारान्तः पुल्लिङ्गः सखि शब्दः इकारान्तः पुल्लिङ्गः सखि शब्दः इकारान्तः पुल्लिङ्गः सखि शब्दः सखा सखायो सखायः। सखा सखायौ सखायः सखा सखायौ सखायः सखा सखायौ सखायः हे सखे हे सखायो हे सखायः। हे सखे हे सखायौ हे सखायः हे सखे हे सखायौ हे सखायः अरे सखायाम सखायो सखीन सखायाम सखायाम थे सखायम सखायम सॉरी सखायम सखायौ सखीन सखायम सखायौ सखीन सखायम सखायौ सखीन सख्या सखीभ्याम सखीभिः। सख्या सखीभ्याम सखीभिः सख्या सखीभ्याम सखीभिः सख्या सखीभ्याम सखीभिः पुल्लिंग जेम चाल से पति शब्द नी जेम सख्ये सखीभ्याम सखीभ्यः। सख्ये सखिभ्याम सखिभ्यः। सख्ये सखीभ्यां सखिभ्यः सख्ये सखीभ्यां सखिभ्यः सख्ये सखीभ्यां सखिभ्यः सख्ये सखिभ्यां सखिभ्यः सख्यः सखिभ्यां सखिभ्यः। सख्यः सखिभ्यां सखिभ्यः सख्यः सखिभ्यां
गुरुजी? सत सख्यः सख्योः सखीनाम्। सख्यः सख्योः सखीनाम्, सख्यः सख्योः सखीनाम्, सख्यः सख्योः सखीनाम्। सख्यु नहीं आवे गुरु जी? सख्यु हाँ नहीं था तीनों पतियों थी तो। हाँ एक मीटर सख्य सख्यु सखी नाम। हाँ सख्युः सखीभ्याम सखीभ्यः बरोबर छे। सख्युः सख्योः सखीनाम। सख्योः सख्योः नहीं सखीनाम, क्यूहू नहीं सख्यु। सख्योः सख्योः सखीनाम, सख्योः सख्योः सखीनाम, सख्योः सख्योः सखीनाम। सख्यौ सख्योः सखीषु। सख्यौ सख्योः सखीषु, सख्यौ सख्योः सखीषु, सख्यौ सख्योः सखीषु। हाँ सख्ये सखिभ्याम सखिभ्यः सख्युः सखिभ्याम सखिभ्यः सख्युः सख्योः सखीनाम सख्यौ सख्योः सखिषु। सख्ये सखीभ्यां सखीभ्यः, सख्युः सखीभ्यां सखीभ्यः, सख्युः सख्योः सखीनां, सख्यौ सख्योः सखीषु। सख्ये सखीभ्यां सखीभ्यः, सख्युः सखीभ्यां सखीभ्यः, सख्युः एक सख्योः सखीनां, तब भूल पड़े छे सख्यौ सख्युः सखीषु। सख्युः ने सख्युः सख्युः सखीभ्यां सखीभ्यः, सख्युः सख्योः सखीनां, सख्यौ सख्योः सखीषु। આખો શબ્દ બોલી જાવ ભાઈ આખો પહેરે સખી हाँ गुरुजी। इकारान्तः पुल्लिङ्गः सखी शब्दः, सखा सखायौ सखायः, सखे सखायौ सखायः, सखायं सखायौ सखीन् सखीन्, सख्या सखीभ्यां सखीभिः, सख्यै सखीभ्यां सखीभ्यः, सख्युः सखीभ्यां सखी सख्युः सखीभ्य सख्युः सख्युः सखीभ्यां सखीभ्यः, सख्युः सख्योः सखीनां, नहीं नहीं भगत सख्यौ। सख्यूहू थी जाए छे एम ज भूल पड़े छे सख्यूहू नहीं सख्यूहू यूहू नहीं कहू सख्युः यूहू हाँ गुरुजी। सख्युः सख्युः नहीं सख्युः सख्योः यूहू नहीं सखीनां, यूहू नहीं यू दीर्घ करवानो ज नहीं सख्यूहू सख्युः हाँ सख्युः सख्योः सखीनां, सख्यौ सख्योः सखीषु। सख्युः ઓકે ભગત આપણે બે શબ્દ થયા ટાઈમ ગુરુજી, વધારે આવી ગયો આમ બે શબ્દમાં ઓલા ઉચ્ચારણ મોકલજો ને આ અત્યારે બધાના। પુલ્લિંગ સહિત બધાના શ્લોક રહ્યો ને ગુરુજી એના? રઘુ રાજા વાળા ને હા ગુરુજી। ઓકે
મને તમે ફ્રી હોય તો કદાચ મને 8-1 વાગે એકવાર મેસેજ કરજો ને, તો હું યાદ આવી જાય મને રાતે. છે, વાંધો નહીં ગુરુજી. હા, જય સ્વામી. સ્વામિનારાયણ.